मनोहरं विलेपनं सुरश्रेष्ठ चन्दनां प्रतिगृह्यतां चन्दनां प्रतिगृह्यताम् आमीरं च कुलालं च हरिद्रादि समन्वितम् नानापरिमलं द्रव्यं गृहाणां परमेश्वरीं गृहाणां परमेश्वरीं भूर्भुवस्सुः श्री भगवते चरणकमलेभ्यो नमः। नाना परिमल द्रव्याणि समर्पयामि। तत्रादो थोड़ी थोड़ी अक्षत पुष्प दुबी बेलपत्र चढ़ाए। हरि ओम अक्षतासोरशेष्टं च कुङ्कुमाक्ता सोशोभिता मया निवेदिता वाक्या गृहाणां परमेश्वरी गृहाणां परमेश्वरी मल्यादिनी